హాయ్ అండి అందరికీ నమస్కారం ఈ గురువారం నేను సాయిబాబాకు చేసుకున్న పూజను చూస్తూ శ్రీ సాయి అష్టోత్తర శతనామలు చదువుకుందాం ఓం నాదాయ నమ ఓం లక్ష్మీనారాయణాయ నమ ఓం శ్రీకృష్ణ రామ మారుత్యాది రూపాయ నమ శేష సాయినే నమ ॐ गोदावरीतटसिरिडिवासिने नमः ॐ भक्तहृदयालाय नमः ॐ सर्वहृद्वासिने नमः ॐ भूतवासाय नमः ॐ भूतभविष्यद्भावर्जिताय नमः ॐ कालातीताय नमः ॐ कालाय नमः ॐ कन्दर्पदमनाय नमः ॐ मृत्युञ्जयाय नमः ॐ अमर्त्याय नमः ॐ मर्तभयप्रदाय नमः ॐ जीवधाराय नमः ॐ भक्तवनसमर्थाय नमः ॐ भक्तवनप्रतिज्ञाय नमः ॐ अन्नवस्त्रदाय नमः ॐ आरोग्यक्षेमधाय नमः ॐ धनमङ्गल्यदाय नमः ॐ बुद्धिसिद्धिदाय नमः ॐ पुत्रमित्रकल कलत्रबन्धुदाय नमः ॐ योगक्षेमवहाय नमः ॐ आपद्बन्धवाय नमः ॐ मार्गबन्धवे नमः ॐ भुक्तिमुक्तिस्वर्गवर्गदाय नमः ॐ प्रियाय नमः ॐ प्रीतिवर्धनाय नमः ॐ अन्तर्यामिने नमः ॐ सच्चिदात्मने नमः ॐ आनन्दाय नमः ॐ आनन्दाय नमः ॐ परब्रह्मिणे नमः ॐ ज्ञानस्वरूपिणे नमः ॐ जगतः प्रीतने नमः ॐ भक्तानां मातृधातृपितमहाय नमः ॐ भक्तभयप्रदाय नमः ॐ भक्तपराधिनाय नमः ॐ भक्तानुग्रहकातराय नमः ॐ शरणागतवत्सलाय नमः ॐ भक्ति शक्ति प्रदाय नम ओं ज्ञानवैर्ज्ञाधाय नम ओम प्रेम प्रदाय नम थैंक यू